ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करभावहै तेजस्विनावधीतमस्तमा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। औपदेशिक धातूनां तुमनन्त रूपाणि। लकारादि गतवर्गे लकारादि धातवः दृष्टवन्तः। इदानीं वकारादि वच् धातुः तस्य तुमनन्तरूपं तुम मिसाल उदित्वा वक्तुं वदितुं वक्तुं वक्तुम् एव सम्प्रसारणं न भवति। सम्प्रसारणं कदा भवति? यदि प्रत्ययः कित् भवति तर्हि। अत्र प्रत्ययः कित्वा न तुमन् तुमन् प्रत्ययः तुमन् प्रत्ययस्य कित्वम् अस्ति वा? नास्ति। अतः सम्प्रसारणं न भवति। केवलं चर्त्वं कृत्वं कृत्वा कृत्वम् अनन्तरं चर्त्वं तेन वक्तुम् इति रूपं। तद्वत् वञ्च् धातुः वञ्चितुं वञ्चितुम्। भवतु वद् धातु तस्यापि सम्प्रसारणं न भवति। सेट् धातु वदितुं वदितुम्। वदि इति औपदेशिक धातुः तस्य रूपं वन्दितु वन्दितुम्। इदित्वात् नुम् सेट् धातुः इतः भवति। प्रत्ययस्तु वलादिः अदधातुकः प्रत्ययः इट् भवति एव। वप् धातुः सम्प्रसारण धातुः वप् अनिट्। वप् टु सो कृषिवलः बीजानि
वपति वक्तुं लब् धातु वक्तुं वक्तुं तस्य निष्ठारूपम् उक्ता उक्त उक्तवान् इति रूपम्। वम् धातु वम् टु वमिट् सेट् एव वमितुं वर्ण एषः धातुः चुरादिगणे वर्तते। सः वर्णयितुं निच्योदयित्वा वर्णे वर्णयितुं वर्णयितुमिति रूपम्। वस् धातु वसति वादिगण धातुः वसितुं वसितुं सम्प्रसारण धातुः एव इष्टाप्रत्यय रूपम् उषितः। उषितुं किल अत्र वस् धातुः प्रथमगणे अस्ति। वस् धातुः वसितुम् अन्यगणे अपि अस्ति। वस् धातु निवासे इति प्रथम गणे अस्ति। प्रथमगणे अनिट् धातुः अन्येषु गणेषु अपि वस् धातुः वर्तते। तत्र सेट् उदाहरणार्थं वस् धातु चुरादिगणे अपि अस्ति वासयति। दिवादिगणे अपि अस्ति वस् धातु दिवादिगणे अदादिगणे अपि। तत्र आच्छादने इति अर्थे प्रयुज्यते। तथापि सेट् धातुः अन्येषु गणेषु सेट् प्रथमगणे अनिट्। प्रथमगण वस् धातुः रूपं किं वादि अनिट् वस्तुं। प्रथमगणे वस् धातोः रूपं वस्तुम् एव अनिट्वात् निवासे अर्थे प्रयुज्यते। वस् टु ड्वेल् टु लिव्। ओके अन्येषु गणेषु आच्छादने ईशावास्यम् इदं सर्वं यत्किञ्च जगत्यां जगत् वास्य इति अबौट् आच्छादने भवतु। वक् धातु वहति वादिगण वोढुं वोढुं सम्यक् उक्तवान्। वोढुं इट्स् करेक्ट्। कथं वोढुम् इति रूपं सिद्ध्यति? वक् प्लस् तुमुन् कथं वोढुम्? अत्र अकारः अकारस्य डकारादेशः अनन्तरं तत् अकारस्य दकारादेशः दुम् अनन्तरं ष्टुत्वं कृत्वा डुम् डकारस्य डकारे परे डकारस्य लोपः किन्तु तः धातोः भग् धातोः अकारस्य ओकारादेशः तेन वोढुम् यथा सग् धातोः रूपं सोढुम् इहैव शक्नोति यः सोढुम् प्राक्शरीरविमोक्षणात् गीतायामस्ति किल। वोढुम् इति रूपं भवति। अनन्तरं वाञ्छ् इति धातुः वाञ्छति वाञ्छितुं वाञ्छितुं तस्य रूपं वाञ्छितुं वादिगरधातुः वाञ्छी इच्छाया तस्य औपदेशिकरूपं वाञ्छी इति धातुः नुमागमं कृत्वा वाञ्छी वाञ्छितुं। विद् धातुः इत्यपि बहुषु गणेषु वर्तते। अत्र विद् धातुः ज्ञाने द्वितीय गण तत्र वेदितुं सेट् धातु वेदितुं ज्ञाने अर्थे यदा भवति द्वितीयगण। विद् धातुः तत्र भवतु द्विवादिगण धातुः विद् वेत्तुं द्विवादिगण विद्यते
यथा अस् धातोः रूपं सत्तायाम् इति अर्थे प्रयुज्यते वेत्तुम् यस् तत्र वेत्तुं भवतु विद् लाभे इति तुदादिगण अथवा तुदादिगण भवतु तुदादिगण धातुः तुदादिगण विद् विद् धातु लाभे लाभे अर्थे प्रयुज्यते विन्दति विद्यया विन्दते मृतम् अमृतम् धातुः यद्यपि धातुः अनिट् तथापि केचित् वैयाकरणाः वदन्ति एषः धातुः सेट् इति अतः अस्य रूपद्वयम् अस्ति अतः वेदितुम् इति रूपमपि अस्ति वेत्तुम् इति रूपम् अस्ति अपि अस्ति अन्येषां वैयाकरणानां मते एषः धातुः सेट् भवति तेन वेदितुम् इति रूपमपि दृश्यते भाषायां भवतु विष् धातु तुदादिगण अनिट् वेष्ट वेष्ट तस्य रूपं वेष्टुं वेष्टुं वेष्ट वेष्टुं प्रवेष्टुं शत्रुमपि भवति शत्रुं कृत्वा वेष्टुं प्रवेष्टुं धातुः वर्तते वर्तेते वर्तन्ते भवादिगण सेट् वर्तितुं वर्तितुम् अङ्गकार्यं कृत्वा उपदा भूत ऋकारस्य गुणादेशः अर् वर्तितुं वृद्ध धातु वादिगण वर्तितुं वर्तितुं तेतेव अनन्तरं व्रज धातुः सेट् व्रजितुं तस्य रूपं व्रजितुं व्रज धातु भवादिगणे एव वर्तते वेष्ट् धातुः वेष्ट् वेष्टि वेष्टने टु कवर् अतः एव द्वेष्टि वेष्टि वाट् वि टै दट् इस् आल्सो काल्ड् वेष्टि धोति what surrounds the body वेष्टि वेष्टि सेट् धातु वेष्टितुं वेष्टितुम् ओके अनन्तरं शकारादि धातु तत्तु पश्यामः आगामि वर्गे इदानीं त्वाप्रत्ययविषये वयं केचित् नियमान् दृष्टवन्तः अतिदेश नियमाः यद्यपि क्लिष्टं भवति तथापि किं करणीयं पठितव्यमेव त्वाप्रत्ययानां कृते अतिदेशः अतिदेशः इत्युक्ते यद्यपि प्रत्ययः त्वाप्रत्ययः कित् प्रत्ययः भवति प्रत्ययेन कित्वात् अङ्गकार्यं गुणादि अङ्गकार्यं निषिध्यते तत्र गुणादि अङ्गकार्यस्य निषेधः भवति अतिदेशः इति उक्तत्वात् तत्र कित्वस्य विकल्पः अथवा कित्वस्य निषेधः भवति तदेव अतिदेशः किल ओके इदानीम् अस्माभिः दृष्टं सम् नाಯ್ಸ್ इस् डन् इतच् नाಯ್ಸ್ अस्माभिः दृष्टं प्रथम अतिदेशः गाङ्कुटादिभ्यः परे अण्णितः इत्युक्ते ङित् णित् प्रत्ययं वर्जयित्वा
भजयित्वा अन्ये प्रत्ययाः ङितः भवन्ति, ङित्वत् भवन्ति। अतः तुमुन् प्रत्ययः वा त्वा प्रत्ययः वा कोऽपि भवतु ङित्वत् भवति। तुमुन् प्रत्ययः न तु ङित्, ङित्वात् अङ्गकार्यं निषेधः। किन्तु कित्, किन्तु त्वा प्रत्यय कित् एव, तस्य ङित्वेन किं प्रयोजनमिति पृच्छेत् तत्र अस्माभिः दृष्टं न त्वा सेट्, यदा सेट् धातुः त्वा प्रत्ययस्य, यदा सेट् त्वा प्रत्ययः भवति तस्य कित्वं न भवति इति एकः नियमः अस्ति। यदा त्वा प्रत्ययः सेट्, यदा त्वा प्रत्ययः सेट्, सेट् त्वा प्रत्ययः भवति तत्र कित्वं प्रत्ययस्य कित्वं न भवति। एतेन अतिदेशेन पुनः ङित्वं भवति, तेन अङ्गकार्यं न भवति। अतः एव कुटित्वा इति रूपं, नो चेत् कोटित्वा इति रूपं सिद्ध्यति इति केचित् अतिदेशाः वर्तन्ते, तदेव वयं दृष्टवन्तः। प्रथमदितेशः गाङ्कुटादिभ्यः इति। द्वितीयः द्विजः इट्, द्विजधातोः उदादिगण, द्विजधातोः परः यः प्रत्ययः सेट् प्रत्ययः भवति सः अपि ङित्वत् भवति। तद्वत् व्यच् धातुः, यचेः व्यच् धातुः कुटादिवत् अस्मिन्ने प्रत्यये परे ङित्वत् भवति। पूर्णधातुः, तत्र पूर्णधातोः सेट् आदधातुकप्रत्यये परे विकल्पेन ङित्, तदपि अस्माभिः दृष्टम्। सेट् त्वा प्रत्ययः, एतत् पूर्वमेव उक्तं, सेट् त्वा प्रत्ययः कित् न भवति, तेन अङ्गकार्यं भवति। उदाहरणार्थं देव प्लस् त्वा, यद्यपि प्रत्ययः कित् किन्तु सेट् धातुः, अतः सेट् प्रत्ययः, तेन कित्वं निषिध्यते, कित्वं न भवति, तेन अङ्गकार्यं भवति एव देवित्वा इति रूपं। तद्वदेव अनन्तरं मृद मृड मृद इति केचित् धातवः वर्तन्ते, तेषामपि त्वा प्रत्यये परे कित् कित् भवति एव। यद्यपि पूर्वम् उक्तं न त्वा सेट्, तस्य निषेधः कृतः। इत्युक्ते सेट् कित् प्रत्यय त्वा प्रत्ययस्य, सेट् त्वा प्रत्ययस्य कित्वं न भवति इति उक्तं पूर्वम्। अत्र एतेषां धातूनां कित्वं पुनः विधीयते। एतेषां धातूनां कृते प्रत्ययस्य कित्वं पुनः विधीयते, तेन मृडित्वा इति रूपम्। उदाहरणार्थम् अतो मर्दित्वा, मृडित्वा, मदित्वा इति रूपाणि। अनन्तरं रुद इत्यादि धातवः सन्ति, तेभ्यः त्वा प्रत्यये परे कित्वम्, एतदपि पूर्ववती एव। अत्रापि केचन धातवः सन्ति, तेषां कित्वं विधीयते इति। तदेव अन्तिम अतिदेशः अस्माभिः दृष्टम् अद्य। अन्य अतिदेशं पश्यामः। उदाहरणार्थं नंबर 8 पूङ् धातुः, पूङ् धातोः सेट् निष्ठा प्रत्यये परे, निष्ठा इत्युक्ते किम्? निष्ठा धातवः, निष्ठा इत्युक्ते धातवः, निष्ठा प्रत्यय निष्ठा इति नाम,
केषां प्रत्ययानां? तवतु त तवतु निष्ठा त प्रत्ययः तवतु प्रत्ययस्य नाम एव निष्ठा इति। निष्ठा इत्युक्ते न तु कर्मनिष्ठा ज्ञाननिष्ठा न तु नितरां स्थितिः। निष्ठा इति केवलं नाम एव, प्रत्ययानां नाम नाम एव, प्रत्यययोः नाम। स तवतु प्रत्ययोः नाम एव निष्ठा इति। अत्र किम् उक्तं? पुङ् धातोः सेटी निष्ठा सेट् निष्ठा प्रत्यये परे सेट् निष्ठा प्रत्यये परे किं भवति? सेट् निष्ठा परे प्रत्यये परे सेट् तथा सेट् निष्ठा ततो सेट् निष्ठा सेट् निष्ठा प्रत्यये परे सेट् निष्ठा प्रत्यये अथवा वा त्वा प्रत्यये परे अपि सेट् निष्ठा प्रत्यये वा त्वा निष्ठा प्रत्यये परे वा परे किं भवति? कित्वं न भवति वा पुङ् धातोः कृते निष्ठा प्रत्ययस्य तथा त्वा प्रत्ययस्य कित्वं कित्वं न भवति कित्वं न भवति। अतः रूपं किं भवति? उदाहरणार्थं पश्यतु। पुङ् प्लस् ता प्रत्ययस्य रूपं किम्? यदि पुङ् धातुः सेट् वा निट् वा? सेट् इति उक्तं किल, अतः सेट् एव, सेट् धातुः एव। पुङ् प्लस् इत सेट् प्रत्ययः अस्ति, निष्ठा प्रत्ययः पुङ् धातोः नकारः इत्वर्णः। प्रत्ययस्य कित्वम् अस्ति वा? नास्ति। कित्वं न भवति इति उक्तम्। पुङ् धातोः निष्ठा प्रत्ययस्य न तु निष्ठा प्रत्यये परे अथवा त्वा प्रत्ययस्य निष्ठा धातोः सेट् प्रत्ययस्य सेट् निष्ठा प्रत्ययस्य वा त्वा प्रत्ययस्य वा कित्वं न भवति। अतः अकित्वात् कित्वं नास्ति। तेन किं भवति? वदतु। अङ्गकार्यं भवति। पो अङ्गकार्यं न निषिध्यते, अतः पो भवति। पो प्लस् इत अनन्तरम् अङ्गकार्यं कृत्वा सन्धिकार्यं पवित। पोङ् प्लस् त पवित। पोङ् प्लस् तवतु पवितवत्। पवितवत् इति प्रातिपदिकम्। तस्य रूपं कथं भवति पुल्लिङ्गे? पवितवान्। पवितवान् पवितवन्तौ पवितवन्तः। तद्वत् पुङ् प्लस् त्वा प्रत्ययस्यापि कित्वं सेट् त्वा प्रत्ययस्य कित्वं निषिध्यते। तेन अङ्गकार्यं कृत्वा पवित्वा रूपम्। पवित्रवती इति प्रातिपदिकं पूर्वम् अस्माभिः दृष्टं। पवित्रवत् तकारान्तस्य पवित्रवत् शब्दस्य रूपाणि पवितवान् पवितवन्तौ। पवितवान् कथं पवितवान् भवति? तवतु अतु प्रत्ययः अतु प्रत्ययस्य असमृद्धिसु परे पदादीर्घत्वम् अनन्तरं नुम् आगमः भवति। तेन यथा पठितवत् पूर्वं दृष्टम् अस्माभिः। पठितवत् पठितवान् पठितवान् पठितवन्तौ पठितवन्तः। विस्तारेण दृष्टं कथं भवति इति। पठितवान् पठितवन्तौ तत्र उपधादीर्घत्वं न भवति, केवलं 1 1 असम्बुद्धि सौ परे एव उपधादीर्घत्वं
नुम् आगमश्च भवति। अन्येषां सर्वनामस् प्रत्ययानां विषये नुम् एव। यदि सर्वनामस्थानप्रत्यये परे प्रातिपदिकस्य नुम् एव भवति। तेन पठितवन्तौ, पवितवन्तौ, पवितवन्तः, पवितवन्तं, पवितवन्तौ, पवितवतः। पवितवतः शस् प्रत्ययः सर्वनाम प्रत्ययतः नुमपि न भवति। स्मर्यते वा? ओके, वेरी गुड। देन नंबर Aditya, 9. this second rule will not apply because earlier we saw in rule number 2, if it is Oshtya Varna, then it will be replaced by Iv Uvan. That rule will not apply. Oshtyavarna will be replaced by That Iyang Uvang Adesha we saw now. Second rule number 2. okay. Iyangvang adeshah. Very good question. वर्णान्त धातोः अच अजादि प्रत्यये परे इयङ् आदेशः न भवति वा? ओके, यदि तदेव प्रश्नः भवानेव वदतु। भू प्लस शप्, shouldn't we do here also इयङ् आदेशः? Then coming uvang adesha, then it will become bhuvati, right, Rajaji? Why don't we do that? Both are angakarya. उभयमपि अंगकार्यमेव। उवङ्गादेशः अपि अंगकार्यम्, गुणादेशः अपि अंगकार्यं भवति। किन्तु यङ् उवङ् आदेशः पूर्वं वर्तते। पूर्वसूत्रम् गुणांगकार्यं 7384, जस्ट नंबर, जस्ट नंबर। यदि एकस्मिन् स्थले उभयोः प्रसक्तिः एकस्मिन् स्थले एकस्मिन् समये एव भवति, तर्हि कस्य नियमस्य प्रसक्तिः भवति? Two rules are simultaneously applicable in the same place, same time also, same moment, same place. तर्हि परसूत्रस्य एव प्रसक्तिः। विप्रतिषेधे, when there is contradiction in terms of application of these sutras, simultaneous application of two sutras, then परसूत्रस्य एव कार्यं भवति। परसूत्रं किं? गुण अंगकार्यं। तेन एव पो भवति, न तु उवङ्। तेन एव भू भो भवति, न तु भवति। ओके, अंडरस्टैंड? Yes. Yes. Okay, so that this point I told, maybe I don't know whether I covered in the notes, but I can remember. Next one, nakara, nakaropad धातुः। नकारोपद धातुः इत्युक्ते किम्? Upada is naka. पदा इस् नकार, नोपधात् नकारः उपधा भवति। भवतु तद्वत् तकारान्त धातुः अकारान्त धातुः धातोः धातोः धातुः च इति इत्येतेभ्यः
इति एतेभ्यः इति एतेभ्यः धातुभ्यः विधीयमानस्य त्वाप्रत्ययस्य कित्वं विकल्प्यते. These are all my words. Okay, not for giving the vritti of the Kashika or other, just from a commentary. Just for your understanding, I just write a simple Sanskritam. You can follow. Nakaro pada dhatuhu ityukte nakaraha upada varnaha. Yasya dhatoho nakaropapada dhatuhu tadvat takaranta dhatuhu spashtameva ante takarah asti. पकारांत धातुः इति एतेभ्यः धातुभ्यः पंचमी धातुभ्यः विधीयमानः कः प्रत्ययः प्रत्ययस्य त्वाप्रत्ययः कित्येव किन्तु कित्वं विकल्प्यते. अवगम्यते. कित्वं विकल्प्यते इति एतत् न तु सूत्रं तु एतत् तु वार्तिकम् इति तत्तु वार्तिकमस्ति. तत्तु सूत्रम्. अतः सूत्रपाठे न दृश्यते. वार्तिकम् एतावत् भवति. नोपदात् तपान्तात् वा इति वार्तिकमस्ति. एतेन वार्तिकेन कित्वं विकल्प्यते. त्वाप्रत्ययस्य कित्वं विकल्प्यते. इदानीं रूपं किं भवति? रूपम् इदानीं पश्यतु. सूत्रमपि अस्ति, वार्तिकमपि अस्ति. वार्तिकमपि अस्ति. सूत्रं क्षम्यतां, सूत्रमपि अस्ति. सूत्रम् एतत् वार्तिकम्. सूत्रपाठे सूत्रमपि दृश्यते. किं तत् सूत्रं? नोपधात् तपान्ताद् वा इति 1 to 23. इदानीं पश्यतु. नकार उपदा धातु. उदाहरणार्थ अस्ति धातु ग्रन्थ ग्रथित्वा इति रूपं. ग्रन्थ धातु ग्रत्नाति ग्रत्नीतः ग्रत्नन्ति इति त्रयादिगण धातुः नवमगण धातुः ग्रन्थ प्लस् त्वा. उपदा वर्णः नकारः अस्ति किल. त्वा प्रत्ययः भवति. तेन किं भवति वदतु. नकारस्य लोपः कदा भवति? नकारस्य लोपः नोपद धातु उदाहरणार्थ. यस्, सम्यक् उक्तवती. कित्वात्. अत्र नकारः कथं भवति? धातुः इति धातुः तेन नकारः भवति वा? न. धातुः न तु इदित्.
भवादिगणे इदित् भवादिगणे धातुः इदित् भवति ग्रन्थ इति धातुः त्रयादिगणे दृश्यते तत्र ग्रन्थ इति धातुः त्रयादिगण धातुः नैन्थ कांजुगेशन त्रयादिः अनिदित् धातुः त्रयादि धातुः अनिदित् भवति कृपया ज्ञायतां तत्र ग्रन्थ धातुः क्रयादिगणे अनिदित् धातुः ग्रन्थ ग्रन्थ प्लस त्वा कित्वम् अत्र विकल्प्यते त्वा प्रत्ययस्य यदि कित्वं नास्ति उदाहरणार्थं कित्व अकित्वपक्षे अकित्वपक्षे किं रूपम् यदि कित्वं नास्ति त्वा प्रत्ययस्य धातुः अनिदित् धातुः एंड सेट अपि भवति तेन ग्रन्थ प्लस त्वा तेन रूपं ग्रन्थित्वा इति रूपं भवति कित्वपक्षे यदि धातुः कित् भवति तर्हि उपदानकारस्य किं भवति वदतु लोपः मुख्य नियमः अस्ति सूत्रमस्ति मया पूर्वमपि उक्तम् एतत् अनिदित् धातोः यः धातुः न इत् न इदित् इदित् धातुः न इदित् इदित् यदि धातुः इदित् भवति तर्हि किं भवति नुम् भवति उपदा उदाहरणार्थं धातु निधि धातुः अस्ति इदित्वात् नुम् भवति तेन निन्द् तद्वदेव कपि इति धातुः कपि कंपने इदित्वात् कण् अन्तरम् अपदान्तनकारस्य अनुस्वारदेश अनुस्वारस्य परस्वर्ण कम्प् इति किन्तु ग्रन्थ धातुः भगवत् धातुः अस्ति ग्रन्थ धातुः इति तुम्प धातुः बहवः धातवः सन्ति तत्र नकारः दृश्यते किन्तु नकारः स्वभावेन स्वाभाविकेन वर्तते तत्र न तु इदित् धातुः इदित्वात् एते धातवः अनिदित् धातवः एतेषां हलन्त अन्ते हल् वर्णः हलन्त अनिदित् धातूनां किति ङिति प्रत्यये परे यदि प्रत्ययः कित्वा ङित्वा भवति तर्हि उपदानकारस्य लोपः भवति इम्पोर्टेंट रूल वी हैव सीन दिस बिफोर राइट अनिदिताम् अलन्त धातूनां किति ङिति प्रत्यये परे नकारस्य लोपः स्मर्तव्यम् एतत् ओके तेन उपदानकारस्य अत्र कित् प्रत्ययः अस्ति उपदानकारस्य लोपः तेन रूपं भवति ग्रथित्वा इति रूपद्वयं ग्रन्थित्वा इति रूपं कथं सिद्ध्यति अकित्वपक्षे कित्वं नास्ति इति मत्वा ग्रन्थित्वा इति रूपं कित्वम् इति कृत्वा ग्रथित्वा इति रूपद्वयं नोपदा धातवः धातुः बहवः धातवः सन्ति ग्रन्थ इति एषः एकः धातुः तत्र तद्वत् गुम्प् इति धातुः अस्ति उदाहरणार्थं गुम्प् तस्य रूपं तद्वत् एव धातुः अस्ति गुम्प् अनिदित् धातुः तत्र धातुः अपि गुम्पित्वा अथवा इति रूपं तद्वत् शन्त तस्य धातोः अपि रूपं कथं भवति शन्तित्वा अथवा शक्तित्वा इति एतानि उदाहरणानि नो उपदा धातवः तकारान्त धातवः पकारान्त तदपि उक्तमेव तकारान्त अत्र ग्रन्थ धातुः तकारान्त धातुः एव तत् पकारान्त धातुः अपि गुम्प् धातुः पकारान्त
नोपदा धातुः तदर्थं ग्रन्थधातुः उदाहरणं पकारान्त धातुः तत्र बहवः धातवः सन्ति गुम्प् धातु तृम्प् इति बहवः धातवः सन्ति तकारान्त धातुः उदाहरणं शन्त् अवगम्यते यस् Yes. भवतु अनन्तरं 10th point 3 more points वंश धातुः वंश इति धातुः अस्ति वंश धातुः लुञ्च धातुः तथा ऋ धातुः अस्ति एतेभ्यः धातुभ्यः च इति एतेभ्यः धातुभ्यः कित् त्वाप्रत्ययस्य कित्वं विकल्प्यते विकल्पः भवति एतत्तु तदर्थं सूत्रम् अस्ति सूत्रपाठे उक्तं वंची लुञ्च युतश्च लुञ्च उतः लुञ्च चकार अनन्तरं यकार युतश्च इति सूत्रम् अस्ति 1 4 वंच धातुः लुञ्च धातुः तथा चिन्तयामि ऋत् धातुः ऋतः ऋत् धातुः न तु ऋत् धातुः एव इदानीं वंच प्लस् त्वा वंच प्लस् इत्वा अत्रापि रूपद्वयं भवति किल रूपद्वयं धातुः वंच धातुः उपदानकारः उपदानकारस्य किं भवति वंच धातुः तत्र उपदानकारः धातुः धातुः इदित्वा अनिदित्वा न द्रष्टव्यम् अनिदित् धातुः भ्वादिगणे वंच धातुः अस्ति चुरादिगणे अपि अस्ति अनिदित् धातुः एव अतः रूपद्वयं वंचित्वा इति एकं रूपम् अन्यरूपं वचित्वा इति अकित्वपक्षे वंचित्वा कित्वपक्षे वचित्वा तद्वत् एव लुञ्च धातोः तथा लुञ्च तस्य रूपं भवति रूपं किं लुञ्चित्वा अथवा लुञ्चित्वा रूपं ऋत् धातुः ऋत् इति सौत्रधातुः न क्षम्यतां ऋत् इति सौत्रधातुः अपि अस्ति किन्तु अत्र ऋत् इति धातुः एव अस्ति सूत्रपाठे अपि धातुः दृश्यते किन्तु अत्र ऋत् इति एव मन्तव्यं ऋत् धातुः ऋत् धातोः रूपं किम् ऋत् ऋ प्लस् त्वा तेन ऋत् प्लस् इत्वा तेन अकित्वपक्षे ऋत् अस्ति तस्य किं भवति इत्वा न कित् अकित्वपक्षे अकित्वपक्षे अङ्गकार्यं भवति अर्तित्वा इति रूपं कित्वपक्षे द्युतित्वा
इति रूपद्वयम् वञ्चित्वा लुञ्चित्वा अर्थित्वा इति अकित्वपक्षे रूपम् कित्तपक्षे वचित्वा लुचित्वा ऋतित्वा कित् कित् कित्वमस्ति प्रत्ययस्य अतः अङ्गकार्यं पदा अङ्गकार्यं गुणाङ्गकार्यं न भवति अनन्तरं 11th पॉइंट तत्र त्रिश त्रिश धातुः मृष अस्ति मृष धातुः कृष इति एतेभ्यः धातुभ्यः एतेभ्यः धातुभ्यः अपि त्वा प्रत्ययस्य कित्वं विकल्प्यते एतेषां धातूनां कृते अपि त्वा प्रत्ययः विकल्प्यते सूत्रमस्ति तृषि ऋषि ऋषेः काश्यपस्य इत्युक्ते काश्यप ऋषि काश्यप मुनीनां कृते विकल्प्यते कित्वं विकल्प्यते इत्यर्थः काश्यप इति आचार्य कश्चित् आचार्यस्य नाम यथा लोपः शाकल्यस्य किल शाकल्यस्य आचार्यनमतेन यकारस्य लोपः यत्र यत्र आचार्यस्य नाम अस्ति व्याकरणशास्त्रे तत्र ज्ञातव्यं तत् विकल्पेन भवति तत् सूत्रं नियमः विकल्पेन भवति काश्यप इति अत्र कस्यचित् आचार्यस्य नाम अतः त्रिश मृष कृष एतेभ्यः विद्यमानस्य त्वा प्रत्ययस्य कित्वं विकल्प्यते तेन रूपं कथं भवति कृतं तद्वदेव त्रिश प्लस त्वा त्रिश इत्युक्ते किं तृष्णा थर्स्ट किल त्रिश धातु तृषित पिपासा थर्स्ट अस्ति त्रिश धातु तृषित त्रिश प्लस ता रूपं वदतु तर्षित्वा तर्षित्वा अकित्वपक्षे अङ्गकार्यं भवति एव अतः तर्षित्वा कित्वपक्षे अङ्गकार्यं न भवति तर्षित्वा मृष धातु तदपि एतावत् एव तस्य रूपं मृष मृषित्वा मर्षित्वा कृष धातुः उपधा ऋकारः तस्य कर्षित्वा कर्षित्वा कृषित्वा okay now the last one which is important very important number 12 तदर्थम् अन्य डॉक्यूमेंट दर्शयामः अन्यत् पत्रिका एकनिमिषम् that is okay just a minute that must be in sun sananda prakriya सूत्राणि धात्वादेशः कुत्रचित् अस्ति अतिदेशः अत्र पश्यतु this is my document on atidesha but it is with sutram so not required but for us at this level
what we saw. Gam Kutadibhya, Nit, Vivasha, Hit, all this is what I taught you. In a simple way I taught. Not into too much. It's all Sananta. Different topic. That the application. Now, this is what Mukyam Prashyatantra. So what I will do. Topic is explain. Ukara upadat, ikara upadacha, ralantat aladehe dhatoho paraha set san pratyaha set tva pratyascha kitau ba kitau optionally vikalpena kitau bhavataha. English translation. Yes, set san pratyaya. San is a pratyaya. So if the dhatu is said, the san pratyaya also can take itagama, therefore said san. Said san when we say dhatu is said. Similarly, when we say pratyaya tva is said, means dhatu is said, that's why it is said. Itagama comes. Valadi also must be there. And of course, tva is valadi, san also. San we are not interested. Va is vikalpa, a kit. Then preceded by a dhatu, this is important. Dhatu aladehe means dhatu beginning with consonant. Ralantat ending with ral. Ral ke varnaha rale santi. What is ral first of all? What is ral? What is ral? Is it the pratyahara or is it? Of course, pratyahara. What else? Okay. Ral pratyahara covers. Ral pratyahara ke varnaha santi. All the consonants. All the consonants except Higher. Yava, not Ayava, because Oh yeah. Ral. Yeah. Okay, Pashyatu. Ayavarat tatra repa hasti asmat arabhya ral etat paryantam sarve vyanjana sarvani vyanjanani yakaram akaram varjigitva. Of course, achaha nasanti. Sarve vyanjanani yakara vakara varjigitva. Right? Accepting those two. Sarve. यदि अन्त्यवर्णः रल् वर्णः इत्युक्ते यकारः नास्ति वकारः नास्ति. एंडिंग विथ रल्. धातोः उपधावर्णः कः? इकारः अथवा उकारः. इकारः उकारः इत्युक्ते ये वर्ण इकारः ईकार उकार उकार इति उपधा. उपधा इस् पेनल्टिमेट्. तर्हि सेट् प्रत्ययः विकल्पेन वा कितौ विकल्पेन कित् भवति. Okay, set we are not interested. I will remove set part. Dhatoho paraha set tva vikalpena kit bhavati. We are interested only in set tva. Then I remove it. Not required for us. Okay. Understand? Yes. Yes. So what are the conditions? The consonants must be, dhatu must be ending with a ral. Number one. And the penultimate should be either Ukara or ikara. And dhatu must end with consonant. Consonant except yava. And followed. No, not except yava. That is okay.
Yeah, consonant ending with ral. Yes, it's Ralanta. Okay, Aladi Dhatu and yes, Aladi Dhatu and ending with the consonant, of course, Ral, excepting Ikara, Ukara. Sorry. And having Upada, Ikara, or Ukara, that is third point. Then Tva Prataye Pare Vikalpena Kitvam Bhavati, right? Done. Udaranam Pashyamaha, Udaranartham, Kaha Udaranam, Lik Dhatu, Udaranartham. Tudadigana, Dhatu, Lik Dhatu, Ante Kimasti, Antyavarnaha, Ral, Ral Varnaha, Kila. Adivarnaha, Hal, Lakara. Upadavarnaha, Ikaraha. अतः लिप् प्लस त्वा रूपं किम् अत्र सेट् धातुः सेट् भवति तेन लिप् प्लस इत्वा सेट् त्वा प्रत्ययस्य एतेन कित्वं विकल्प्यते अकित्वपक्षे लेखित्वा कित्वपक्षे लिखित्वा इति रूपद्वयं सिंपल ओके लिक् प्लस त्वा तद्वत् अन्य उदाहरणं द्युत् धातुः उपदावर्णः उकारः उपदावर्णः उकारः अन्त्यवर्णः रल् आदिवर्णः हल् तेन किं भवति द्युत् द्योतित्वा यस् अकित्वपक्षे द्योतित्वा कित्वपक्षे द्योतित्वा तद्वत् सिद्ध सिद्ध धातुः तस्य रूपं सिद्ध अन्त्यवर्णः रल् आदिवर्णः हल् उपदावर्णः उकार सेट् धातुः एव कित्वं विकल्प्यते तेन रूपं सेदित्वा अथवा सिद्धित्वा इति रूपद्वयम् रुच् धातुः उपदाकारः रुच् प्लस त्वा रोचित्वा यस् सो रोचित्वा अथवा रुचित्वा इति रूपद्वयम् अंडर्स्टैंड okay up to this 12 atideshas we have seen. What else is pending? What else to be seen? Mukhya, which we have not covered. What do you think? Atideshas, list 12 points. Can summarize in the form of a table also. Then takaradi dhatu prataya pare, so dhatu adesha, etc. we saw. And angakarya, what are nishedaha and all we saw. And iyangavanga adesha, yanadesha, all those things. Samprasana dhatu, nalopi. This is what I said, nalopi dhatu. Then Rikaranta, Oshti Purva Rikaranta Dhatuna Mura Adeshaha. Then Ira Adeshaha, Rikaranta. All these things we saw. Now, important thing is anything which you feel important. About this Svaprataya. What is that? Svaprataya, Svapratayaha, Sva. Dhatuhu, the Pratyaha, Chit Pratyaha, of course. Adhatuka Pratyaha, yes. Paladi, Kila, Paladi. Ataha, it agamaha, bhavati. Yada dhatuhu, set bhavati, tada it agamaha, bhavati. Kutrachit, yadyapi dhatuhu set, tatapi itahava na bhavati. That we have to see. You understand what I'm saying? Yes. Yada dhatuhu set bhavati, dhatuhu api set. Set dhatuhu
प्रत्ययः अपि आदधातुकप्रत्ययः एव फलादि, अतः इट् आगमः भवति एव। यदि धातुः न सेट् तर्हि अनिट् धातुः अनिट् तर्हि इटागमः न भवति। कुत्रचित् यद्यपि धातुः सेट् तथापि इट् न भवति। दिस् इस् द थर्ड कंडीशन। So therefore it agama vyavastha, that is the next topic. As we have seen in Nishta, so too here it agama vyavastha tva pratyayasya. So it agama vyavastha yadi dhatu set bhavati pratyayah api set eva adadhatuka aladi pratyayah eva atah it agama bhavati eva. Etattu spashtam eva, right? Anything to be discussed on the first point? Nothing, because spashtam it is. धातुः सेट् धातु प्रत्ययः वलादि, अतः इटः भवति एव। सेकेंड वन पॉइंट, धातुः अनिट् प्रत्ययः तु सेट् एव, वलादि एव, वलादि आदौ प्रत्ययः एव, तथापि इट् आगमः न भवति, तदपि स्पष्टमेव। अत्र किञ्चित् न विचारणीयं, किन्तु यदा धातुः सेट् तत्र तदा प्रत्ययः यद्यपि प्रत्ययः वलादि आदधातुकप्रत्ययः तथापि इटः न भवति। एतत् न स्पष्टम्, एतदेव विचारणीयं, रैट्? तस्य एव विचारं कुर्मः। अंडर्स्टैंड? So now we have to discuss point by point. That we will do in the next class. Only one thing I will tell, stop, which you know. You remember Shri Dhatuhu. If I write, I think you will say Shri Dhatuhu Tata Uganta Dhatuhu. Uganta Dhatuhu. Shri Dhatuhu Dhatoho Tata Uganta Dhatoho Paraha Parasya Tva Pratyayasya Tva is beginning with Takara. Takaradi Pratyayasya Takaradi Pratyayasya Tva Pratyayasya. What happens? It agamaha na bhavati. That is this rule in Nishta. This rule, first rule, this is the first rule. In Nishta, we have seen. You have the Nishta document. Please see. I will also show you that it rules when it will come. That is a common rule. For Ta Pratyaya also it is applicable, and here also it is applicable. Shri Dhatu and Ugana Dhatu followed the Krit Pratyaya. Itagama is negated. Right? So Kit Pratyaya followed by, yes, not Takaradi. Sorry, I did a mistake. It's Kit Pratyaya, not Takaradi. I'll correct it. Kit Pratyaya, not Takaradi. Follow. So that rule already we have seen. So therefore, so Parasya. So Tva Kittam should be there, should not be removed. Okay. So Kit Pratyayasya. Tva Pratyaya being Kit. Suppose if Kittam is lifted by some Atidesha, then Itagama will come. Please note. When Kittam is not lifted, then Itagama na bhavati. Okay. We will do vichara on this next class. We'll stop here. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Who said Tva Pratyaya Rupam is simple?
It's not simple. You see how many rules are there? Hmm. It's similar to Nishta only. Tva pratyaya is difficult. Equally. Okay. Even it has got implication in the Karaka. Okay. But we are going slowly. Hope you will following. Okay. Yes. Dhanyawadaha. ಧನ್ಯವಾದ ಧನ್ಯವಾದಗಳು. ಧನ್ಯವಾದಗಳು ಗುರುಜಿ.